यतः वयं वर्तमानकालरूपं व्युत्पादयितुमिच्छामः अत्र वयं लट् लकारं योजयामः सूत्रमस्ति वर्तमाने लट् नाम वर्तमाने अर्थे धातोः लट् प्रत्ययः परश्च भवति अनन्तरं किञ्चित् सूत्रमस्ति अनन्तरं पश्यामः तदनन्तरम् इदानीं लट् इति प्रत्ययस्य परिष्कारः कार्यः अतः हलन्तं हा, इत्यनेन तकारस्य लोपः पुनः अकारस्य लोपः अपि भवति उपदेशे अच्चन नासिक इत् इत्यस्मात् अतः इदानीं भू इल् इदानीं लकारस्य स्थाने पुरुषसूचक वचनसूचक प्रत्ययः यह योजनीयः अस्ति यतः पूर्वं सुप् इति Uh, किञ्चित् सूत्रमासीत् सु औजस् तथैव अत्र तिप् इति किञ्चित् सूत्रमस्ति नाम तिप् तस्झि सिप् थस्थ मिप्वस्मस् ताथां झ थासाथां था ध्वम् इड्वहिमहि लस्य पुनः धातोः इत्येतयोः अनुवृत्तिः अत्र अष्टादशप्रत्ययाः निरूपिताः प्रथमं प्रथमम्पदिनः अनन्तरम् आत्मनेपदिनः तर्हि एतेषु कथमः प्रत्ययः पुनः वयम् पश्यामः प्रथमं सूचयति लः परस्मैपदम् नाम एते अष्टादश आदेशाः सर्वे अपि परस्मैपदिसंज्ञकाः किन्तु वयम् जानीमः यत् यद...

भवति आन इति किं यथा शानचस्ति अनेन इदानीं ज्ञातं यत् प्रथमनवप्रत्ययाः सूचकाः सन्ति इति पुनः इदानीं वयं जानीमः एते तिङः त्रीणि त्रीणि प्रथममध्यमोत्तमाः

यतः अस्माभिः भवति इति अपेक्षितमस्ति नाम प्रथमपुरुषान्तम् एकवचनान्तम् रूपम् स च प्रत्ययः तिप् अस्ति अस्तु तर्हि भू तिप् इति अभवत् अग्रे किम् सर्वदा अत्र गणप्रत्ययः विकरणप्रत्ययः योजनीयः भवति तद् सामान्यव्याकरणविषयः प्रायेण अस्माभिः सः अंशः ज्ञातः एव तत्कर्तुम् प्रथमं तिप् इत्यस्य सार्वधातु का कार्या तच्च सूत्रम् तिङित् सार्वधातुकं यदि तिङ इत्येषु अन्यतमः प्रत्ययः अथवा शकार इति इत् तस्मिन् प्रत्यये वर्तते तर्हि सार्वधातुकसञ्ज्ञा भवति अतः तिप् इति

यदि इको यन चीति उपयज्य रूपम कल्पयामः तर्हि भवति इति भवति तद अनपेक्षितं हितोपिकंचता आवश्यकं भू इत्यस्य ऊकारस्य गुणः अपेक्षितः अस्ति कथं कुर्मः असतो पुनः अत्र

याहा शप भू इत्यस्मात අනंत्रम හිතमाित भू अග सं्य क अतहात्र युගप भू प भ अග सं्यක स्था අන सार्वधාතු कार्दාाතුක ය हो इत්‍යන सर्पी कार्यमस्ते

तत्र शकारः अस्ति अतः तिंषित सार्वधातुकम अस्ति तिं वा शित्वा अत्र यतः इष् इति इत्वर्तते शप अपि सार्वधातुक संज्ञाकः अतः सार्वधातुके परे अथवा आर्दधातुके परे अंगस्य गुणः भवति अत्र सार्वधातुके परे अस्ति यतः शप् इति सार्वधातुकं सार्वधातुके परे अंगस्य गुणः अंग भू

अत्र एकवचनान्तम् रूपम् अपेक्षितमासीत् अतः भूतिप् भू तिप् इदानीम् अस्ति शप् अपवादाः सन्ति किन्तु अत्र यतः भुआदिगणे अस्ति शप् इत्येव विकरणप्रत्ययः तर्हि इदानीम् अत्र भागत्रयमस्ति तर्हि भू प् तिप् पुनः परिष्कृत्य